मयं भन्ते संघो इमं बुद्धबिम्बं सब्बेहि देवमनुष्येहि पूजनत्थाय इमस्मिन् विहारे दानं देम प्रतिष्ठापेन द्वितीयन्ति मयं भन्ते संघो इमं बुद्धबिम्बं सब्बेहि देवमनुष्येहि पूजनत्थाय इमस्मिन् विहारे दानं देम प्रतिष्ठापेन तृतीयन्ति मयं भन्ते संघो इमं बुद्धबिम्बं सब्बेहि देवमनुष्येहि पूजनत्थाय इमस्मिन् विहारे दानं देम प्रतिष्ठापेन इदं मे पुण्यं अनागते बोधियानं प्रतिलाभाय संवर्तन्ते निब्बानस्य तच्चयो होतु साधु साधु साधु। त्यानंतर अर्थपरिष्कार साधु साधु साधु। मयं भन्ते संघो इमं अर्थपरिष्कारं अनुत्तरं पुण्यक्षेत्रं भिक्षुसंघस्य दानं देम पूजेम इदं मे अर्थपरिष्कारं दानान भावेन अनागते एहि भिक्षु भावाय तच्चया होतु। द्वितीयन्ति मयं भन्ते संघो इमं अर्थपरिष्कारं अनुत्तरं पुण्यक्षेत्रं भिक्षुसंघस्य दानं देम पूजेम इदं मे अर्थपरिष्कारं दानान भावेन अनागते एहि भिक्षु भावाय तच्चया होतु। तृतीयन्ति मयं भन्ते संघो इमं अर्थपरिष्कारं अनुत्तरं पुण्यक्षेत्रं भिक्षुसंघस्य दानं देम पूजेम इदं मे अर्थपरिष्कारं दानान भावेन अनागते एहि भिक्षु भावाय तच्चया होतु। साधु साधु साधु। हे म्हणायचे आपण सर्वांना, तर मी म्हणेन त्यानंतर आपण म्हणायचं इमं बोधिवृक्षं सब्बेहि देवमनुष्येहि पूजनत्थाय इमस्मिन् विहारे दानं देम
पूजेम द्वितीयंपि इमं बोधिवृक्षं सद्भिः देवमनुष्यैः पूजनार्थाय इमस्मिन् विहारे दानं देम पूजेम तृतीयंपि इमं बोधिवृक्षं सद्भिः देवमनुष्यैः पूजनार्थाय इमस्मिन् विहारे दानं देम पूजेम साधु साधु साधु. त्यानंतर कप्पवृक्षदान गाथा म्हणायची आहे. मी म्हणेन तसं आपण म्हणायचं. मयं भन्ते संघो इमं कप्पवृक्षं आयस्मन्तं भिक्षुसङ्घस्य दानं देम पूजेम इदं मे पुण्यं सब्बलाभं पतिलाभाय संवत्तन्तु निब्बानस्य पच्चया होतु. द्वितीयंपि मयं भन्ते संघो इमं कप्पवृक्षं आयस्मन्तं भिक्षुसङ्घस्य दानं देम पूजेम इदं मे पुण्यं सब्बलाभं पतिलाभाय संवत्तन्तु निब्बानस्य पच्चया होतु. तृतीयंपि मयं भन्ते संघो इमं कप्पवृक्षं आयस्मन्तं भिक्षुसङ्घस्य दानं देम पूजेम इदं मे पुण्यं सब्बलाभं पतिलाभाय संवत्तन्तु निब्बानस्य पच्चया होतु. साधु साधु साधु. त्यानंतर आहे धम्मध्वज दान पूजा गाथा. मी म्हणेन तसं म्हणायचं आपण सर्वांनी. चालू झालं वाटते. दोन्ही राहू द्या, दोन्ही राहू द्या. तर म्हणायचं आपण. इतिपि निरोध समापत्तितो उत्थयित्वा निसिन्नस्य विय भगवतो अरहतो सम्मा सम्बुद्धस्य धम्मञ्च इमिना धजेन तथागतस्य उद्देशे पूजेम. द्वितीयंपि इतिपि निरोध समापत्तितो उत्थयित्वा निसिन्नस्य विय भगवतो अरहतो सम्मा सम्बुद्धस्य धम्मञ्च इमिना धजेन तथागतस्य
उद्देशे पूजेम तत्यंपि इतिपि निरोध समापत्तितो उत्थयित्वा निसिन्नस्य विय भगवतो अरहतो सम्मा सम्बुद्धस्य धम्मञ्च इमिना धजेन तथागतस्य उद्देशे पूजेम इदं मे पुण्यं आसवक्षया वहं होतु निब्बानस्य पच्चयो होतु इदं मे पुण्यं सब्बे सत्ता सब्बे देवा सब्बे भूता सब्बे नागा सब्बे मनुष्या सब्बे अमनुष्या अनुमोदन्तु सब्ब दुःखा पमुच्यन्तु साधु साधु साधु. त्यानंतर कठीणची वरदान गाथा आहे. मी म्हणेन तसं आपण सर्वांनी म्हणायचं. मयं भन्ते संघो इमं कठिनचीवरं भिक्षु संघस्य दानं देम पूजेम कठिनं अत्थरेतुं द्वितीयंपि मयं भन्ते संघो इमं कठिनचीवरं भिक्षु संघस्य दानं देम पूजेम कठिनं अत्थरेतुं तत्यंपि मयं भन्ते संघो इमं कठिनचीवरं भिक्षु संघस्य दानं देम पूजेम कठिनं अत्थरेतुं इदं मे पुण्यं आसवक्षया वहं होतु निब्बानस्य पच्चयो होतु इदं मे पुण्यं सब्बे सत्ता सब्बे देवा सब्बे भूता सब्बे नागा सब्बे मनुष्या सब्बे अमनुष्या अनुमोदन्तु सब्ब दुःखा पमुच्यन्तु साधु साधु साधु. आता शेवटची गाथा आहे. संघ मी म्हणेन तसं आपण सर्वांनी म्हणायचं आहे. मयं भन्ते संघो इमं पानीयं भेषजं सह परिक्खारं अनुत्तरं पुण्यक्षेत्रं भिक्षु संघस्य दानं देम पूजेम द्वितीयंपि मयं भन्ते संघो इमं पानीयं
भेषजं सपरिक्खारम् अनुत्तरं पुण्यक्षेत्रं भिक्षुसङ्घस्य दानं देम पूजेम तत्यंपि मयं भन्ते संघो इमं पानीयं भेषजं सह परिक्खारम् अनुत्तरं पुण्यक्षेत्रं भिक्षुसङ्घस्य दानं देम पूजेम इदं मे पुण्यं आसवक्षया वहं होतु निब्बानस्य पच्चयो होतु इदं मे पुण्यं सब्बे सत्ता सब्बे देवा सब्बे भूता सब्बे नागा सब्बे मनुष्या सब्बे अमनुष्या अनुमोदन्तु सब्ब दुःख पमुच्यन्तु साधु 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 पुण्यानुमोदन मयं भन्ते संसार कंतारो सब्ब दुःख मोचनत्थाय निब्बानं सच्छीकरणत्थाय कम्मञ्च कम्मविपाकञ्च सद्धायित्वा तिसरणेन सद्धिं पञ्चाङ्ग अष्टाङ्ग शीलानि समादयित्वा मम परलोकगतस्य ज्ञातिसमूहस्य मम कल्याणमित्तं च इमं बुद्धबिम्बं दानं इमं संघदानं इमं अट्ठपरिक्खारदानं इमं नानाविध दानवत्थुनि आयस्मन्तो दक्षिणोदकं सिञ्चित्वा दानं देतं तं यथा सुखं परिभुञ्जन्तु इदं नो ज्ञातिनं होतु सुखिता होन्तु ज्ञातयो इदं नो ज्ञातिनं होतु सुखिता होन्तु ज्ञातयो इदं नो ज्ञातिनं होतु सुखिता होन्तु ज्ञातयो उन्नमे उदकं वट्टं यथा निन्नं पवत्तति एवमेव इतो दिन्नं ज्ञातीनं पेतानं उपकप्पति यथा वारिवः पुरा परिपुरन्ते सागरम् एवमेव
ito dinnang ඥාතිනං පේතානං උපකප්පති එත්තවතාච අම්හිහි සම්භතං පුඤ්ඤ සම්පදං සබ්බේ දේවා අනුමෝදන්තු සබ්බ සම්පත්ති සිද්ධියා ආකාශට්ඨා ච භූමට්ඨා දේවානාගා මහිද්దికා පුඤ්ඤන්තං අනුමෝදිත්වා චිරං රක්ඛන්තු බුද්ධ ශාසනං ආකාශට්ඨා ච භූමට්ඨා දේවානාගා මහිද්దికා පුඤ්ඤන්තං අනුමෝදිත්වා චිරං රක්ඛන්තු ධම්මදේශනං ආකාශට්ඨා ච භූමට්ඨා දේවානාගා මහිද්దికා පුඤ්ඤන්තං අනුමෝදිත්වා චිරං රක්ඛන්තු මං පරන්ති ඉමිනා පුඤ්ඤ කම්මේන මාමේ බාල සමාගමු සතං සමාගමු හෝතු යාව නිබ්බාන පත්තියා කුදිට්ඨියාන සංයුජ්ජේහං සුදිට්ඨියා දානානි සංයුත්තා හෝති පසන්නා ලෝක සමාතක සුවන්නතා සුසරතා සුසංඛානං සුරුපාතං අධිපච්චෝ පරිවාරෝ ලාභියං ජාති ජාතියං සහභිඤ්ඤාය මහතේජ ගම්භීර සාගරෝපම සබ්බ ධම්මේන සේඛෝහං භාවේයං ජාති ජාතියං දේවෝ වස්සතු කාලේන සස්ස සම්පත්ති සිද්ධියා පීතෝ භවතු ලෝකෝ ච රාජා භවතු ධම්මිකෝ ඉදං නෝ දානං ඉදං නෝ සීලං ඉදං නෝ භාවනා අනුශීලනං ඉදං නෝ සද්ධම්ම දේශනං පරිත්ත සුත්ත සවනං ඉදං නෝ නානා පුඤ්ඤං ආසවක්ඛයා වහං හෝතෝ නිබ්බානස්ස පච්චය හෝතෝ පේතලෝකේ තිරච්ඡාන නිරයෝච අවිචිතෝ හීනකුලේ न जायामि जाति जाति
भवा भवे वसुंधरा देवभूमि संधिकत्वा समागता इदानीं कुशलकर्माणि तुम्हें जानथ वसुंधरा सखी हो तो भवतो तिष्ठतो इमे हि पुण्यकर्मे हि सब्बे सत्ता सुखिता हुन्तु सब्ब दुःखा पमुच्यतो निब्बानस्य पच्चया होतु साधु